ब्रह्मरेण्यम् अग्निमिन्द्रम् वयोधसम् गायत्री छन्द इन्द्रियम् श्रविङ्गाम् वयोदधत् वेत्राद्यस्य होतर्गजा होतायक्षच्छुचिव्रतम् तनोनपादमुद्भिदम् ज्ञानगर्भमदिति दधे शुचिमिन्द्रम् वयोधसम् उष्णीयाञ्छन्द इन्द्रियम् दित्यवाहङ्गाम् वयोदधते वेत्राद्यस्य होतर्गजा होतायक्षदीरेण्यम् ईडितम् वृत्रहन्तवम् इडाभिरीड्यगुंसः सोममिन्द्रम् वयोधसम् अनुष्टुभञ्छन्द इन्द्रियम् त्रिवत्सङ्गाम् वयोदधते वेत्वाद्यस्य होदर्गजा होदायक्षत्सु बर्हिषदम् पूषण्वन्तममर्त्याम् सीदन्तम् बर्हिषि प्रिये अमृतेन्द्रम् वयोधसम् हृदीच्छन्द इन्द्रियम् पञ्चाविङ्गाम् वयोदधते वेत्प्राज्यस्य होदर्गजा होदायक्षद्व्यजस्वतीः सुप्रायणारुतावृधः द्वारो देवीर्हिरण्ययेः ब्रह्माण इन्द्रम् वयोधरम् पङ्क्तिम् छन्दैहेन्द्रियम् सूर्यवाहङ्गाम् वयोदधते वेत्प्राज्यस्य होदर्गजा होदायक्षत्सुपेशसे सुशिल्पे बृहति बुभे नक्तोषासा न दर्शते विश्वमिन्द्रम् वयोधसम् त्रष्टुभञ्छन्द इन्द्रियम् अष्ठवाहङ्गाम् वयोदधते वेत्पाज्यस्य होदर्गजा होतायक्षप्रचेतसा देवानामुत्तमयसः होता रादैव्या कवी सयुजेन्द्रम् वयोधसम् जगतीच्छन्दैहेन्द्रियम् अनड्वाहङ्गाम् वयोदधते वेत्वाद्यस्य होदर्गजा होतायक्षद्वेशस्वतीः तिस्रो देवीर्हिरण्ययेः भारतीर्बृहतीर्महीः पतिमिन्द्रम् वयोधसम् विराजन् छन्दैहेन्द्रियम् धेनुङ्गान्नवयोदधत् वेत्राज्यस्य होदर्यजा होतायक्षत्सुरेतसम् त्वष्टारम् पुष्टिवर्धनम् रूपाणि बिभ्रदम् पृथगे पुष्टिमिन्द्रम् वयोधसम् विपदम् छन्दैहेन्द्रियम् वशानङ्गान्नवयोदधत् वेत्राज्यस्य होदर्गजा होदायक्षच्छतक्रतुम् हिरण्यवर्णमुच्छिनम् वसनाम् बिभ्रदम् वसिम् भगमिन्द्रम् वयोधसम् अगुभम् छन्दैहेन्द्रियम् वसाम् वेहतङ्गान्नवयोदधते वेत्वाद्यस्य होदर्गजा होदायक्षत्स्वाहाकृतीः अग्निम् गृहपतिम् पृथक् वरुणम् भेषजम् कविम् क्षत्रमिन्द्रम् वयोधसम् अतिच्छन्दसम् छन्द इन्द्रियम् बृहदृषभङ्गान्नवयोदधत् वेत्वाद्यस्य होदर्गजा ईशानाञ्जगतोऽस्य वेङ्कटपतेर्विष्णोपराम् प्रेयसी तद्वक्षस्थलनित्यवासरसिकाम् चक्षान्ति संवर्धिनीम् पद्मालङ्कृतपाणिपल्लवयुगाम् पद्मासनस्थाम् श्रियाम् वात्सल्यादिगुणाज्वलाम्
భగవతీ వందే జగన్మాతర శ్రీయకాంతాయ కళ్యాణ నిధయేత్సినా శ్రీవేంకట నివాసాయ శ్రీనివాసాయ మండల ఒక పరి ఒక పది వయ్యారమై ఒక పరి ఒక పరి వయ్యారమై ముఖమున కలల మొలచిన కూడే ఒక పరి ఒక పరి వయ్యారమై ముఖమున కలల మొలచిన కూడే ఒకవరి వయ్యారమై జగదేకపతి మేన చల్లిన కర్పూర తులి జిగికొని నను వంగ చిందగాను జగదేకపతి మేన చల్లిన కర్పూర తులి చిందగాను ముగి చంద్రముఖి పురమునాగి చంద్రముఖి పురమునాని గన పొగరు దిగూసిన తూడ ముగి చంద్రముఖి పురమునాని గన పొగరు దిగూ ఒకవరి వయ్యారమై ముఖమున కలల మొలచిన కూడే ఒకవరి వయ్యారమై వయ్యారమై మెరగ శ్రీ వెంకటేశు మేన సింగరముగను మెరగ శ్రీ వెంకటేశు సింగరముగను తరచైన సుమ్ములు శ్రీ వెంకటేశు మేన సింగరముగను తరచైన సుమ్ములు తరియోడి అలమే
ஓ.